नमस्सर्वेभ्यः सुसायं च। अद्य संस्कृतसाहित्य इतिहासे आदौ भक्तिकाव्यानाम् इतिहासं पठामः। तत्र क्रिस्तोः पूर्वं प्रथमशताब्द्यां कालिदासः श्यामलादण्डकं लिखितवान्। सप्तमशताब्द्यां मयूरः सूर्यशतकं, तत्र शतपद्यानि वर्तन्ते, सूर्यशतकं नाम काव्यं लिखितवान्। अनन्तरं सप्तशताब्द्याः उत्तरार्धे अष्टमशताब्द्याः पूर्वार्धे कुलशेखरवर्मा नाम कैरलीयः मुकुन्दमालां लिखितवान्। अष्टमशताब्द्यां शङ्कराचार्यः सौन्दर्यलहरी, शिवानन्दलहरी, कनकधारास्तवं, मातृपञ्चकं च लिखितवान्। तत्र सौन्दर्यलहरी शिवानन्दलहरी चेति काव्यद्वये शतपद्यानि वर्तते। मातृपञ्चके यथा नाम एव सूचयति 5 पद्यानि वर्तन्ते। नवमशताब्द्यां मूककविः मूकपञ्चशती नाम 500 पद्ययुक्तं भक्तिकाव्यं लिखितवान्। तत्र अनन्तरम् एकादशशताब्द्यां कृष्णलीलाशुकः बिल्वमङ्गलः वा कैरलीयः श्रीकृष्णकर्णामृतं नाम पद्यं भक्तिकाव्यं लिखितवान्। श्रीकृष्णकर्णामृते आश्रव नाम्नि अध्यायत्रयं वर्तते। तत्र 300 पद्यानि अपि वर्तन्ते। त्रयोदशशताब्द्यां वेङ्कटनाथः वेदान्तदेशिकः वा दयाशतकं पादुकासहस्रं च लिखितवान्। षोडशशताब्द्याम् अप्पय्यदीक्षितः वरदराजस्तवः नाम 100 पद्ययुक्तं भक्तिकाव्यं लिखितवान्। षोडशशताब्द्यामेव कैरलीयः नारायणभट्टपादः नारायणीयं नाम 100 पद्ययुक्तं भक्तिकाव्यं लिखितवान्। सप्तदशशताब्द्यां नीलकण्ठदीक्षितः आनन्दसागरस्तवः शिवोत्कर्षमञ्जरी नाम काव्यद्वयं लिखितवान्। सप्तदशशताब्द्यामेव जगन्नाथपण्डितः गङ्गालहरी करुणालहरी च लिखितवान्। अष्टादशशताब्द्यां नारायणतीर्थः कृष्णलीलातरङ्गिणी नाम भक्तिकाव्यं लिखितवान्। तत्र तरङ्ग नाम्नि 12 अध्यायाः वर्तन्ते। अनन्तरं सुभाषितानाम् इतिहासं पठामः चेत् तत्र पञ्चमशताब्द्यां सुन्दरपाण्ड्यः नीतिद्विषष्टिका नाम्नि ग्रन्थं लिखितवान्। तत्र 16,100 पद्यानि वर्तन्ते। सप्तमशताब्द्यां भर्तृहरिः नीतिशतकं वैराग्यशतकं च लिखितवान्। अष्टमशताब्द्यां शङ्कराचार्यः मोहमुद्गरं लिखितवान्। नवमशताब्द्यां दामोदरगुप्तः शम्भलीमतम् उत कुट्टनीमतं नाम ग्रन्थं लिखितवान्। रत्नाकरः वक्रोक्तिपञ्चाशिकां लिखितवान्। भल्लडः भल्लडशतकं लिखितवान्। दशमशताब्द्याम् अमितगिरि सुभाषितरत्नसन्दोहं नाम ग्रन्थं लिखितवान्। एकादशतमशताब्द्यां क्षेमेन्द्रः चारुचर्या नाम 100 पद्ययुक्तं
सुभाषितग्रन्थं लिखितवान्। समयमातृका नाम ग्रन्थं लिखितवान्। कलाविलासः नाम ग्रन्थमपि क्षेमेन्द्रः लिखितवान्। तत्र समयमातृका नाम ग्रन्थे 5 अध्यायाः सन्ति। कलाविलासः नाम ग्रन्थे 10 अध्यायाः च सन्ति। 12तमशताब्द्यां शम्भु नाम कविः अन्योक्तिमुक्तालता नाम ग्रन्थं लिखितवान्। 12शताब्द्याः उत्तरार्धे 13शताब्द्याः पूर्वार्धे च जल्हणः मुग्धोपदेशः नाम ग्रन्थं लिखितवान्। 13शताब्द्यां शिल्हणः शान्तिशतकं नाम ग्रन्थं लिखितवान्। 13शताब्द्यामेव वेङ्कटनाथः वेदान्तदेशिकः वा सुभाषितनीवी नाम ग्रन्थं लिखितवान्। सुभाषितनीवी नाम ग्रन्थे 45 पद्यानि सन्ति। 17शताब्द्यां नीलकण्ठदीक्षितः अन्यापदेशशतकं नाम ग्रन्थं लिखितवान्। अनन्तरं तत्र 11शताब्द्यां कवीन्द्रवचनसमुच्चयं नाम 25,500 पद्ययुक्तं ग्रन्थं वर्तते। श्रीधरदासस्य 12शताब्द्यां श्रीधरदासस्य सदुक्तिकर्णामृतं नाम ग्रन्थे 24 पद्यानि वर्तन्ते। 12शताब्द्यामेव सोमेश्वरः अभिलषितार्थचिन्तामणि नाम ग्रन्थं लिखितवान्। 12शताब्द्याः उत्तरार्धे 13शताब्द्याः पूर्वार्धे जल्हणः सूक्तिमुक्तावली नाम ग्रन्थं लिखितवान्। सूक्तिमुक्तावली नाम ग्रन्थे 28 पद्यानि सन्ति। 14तमशताब्द्यां सायणाचार्यः सुभाषितसुधानिधिः नाम ग्रन्थं लिखितवान्। 14शताब्द्यामेव शार्ङ्गधरः शार्ङ्गधरपद्धतिः नाम 5,000 पद्ययुक्तं ग्रन्थं लिखितवान्। 15शताब्द्यां वल्लभदेवः सुभाषितनीवी नाम ग्रन्थं लिखितवान्। तत्र 50,300 लेखकानां 35,000 पद्यानि वर्तन्ते। अनन्तरं गद्यकाव्यानाम् इतिहासं पश्यामः चेत् सप्तमशताब्द्यां बाणः हर्षचरितं नाम आख्यायिका कादम्बरी नाम कथां च लिखितवान्। सुबन्धुः वासवदत्तां लिखितवान्। दण्डी दशकुमारचरितं नाम आख्यायिका अवन्तिसुन्दरी कथा च लिखितवान्। तत्र दशकुमारचरिते अध्यायाः उच्छ्वास इति नाम्नि वर्तन्ते। तत्र 8 उच्छ्वासाः सन्ति। अनन्तरं दशमशताब्द्यां धनपालः तिलकमञ्जरी नाम ग्रन्थं लिखितवान्। 12शताब्द्यां वादीभसिंहः ओडयदेवः वा तस्य नामद्वयमस्ति। वादीभसिंहः ओडद्वयः वा चिन्तामणिः नाम ग्रन्थं लिखितवान्। 13शताब्द्याः उत्तरार्धे 14शताब्द्याः पूर्वार्धे च विद्यानाथः अगस्त्यः वा कृष्णचरितं लिखितवान्। सः एव प्रतापरुद्र यशोभूषणं नाम चरित्रकाव्यमपि लिखितवान्।
पञ्चदशशताब्द्यां वामनभट्टबाणः भीमभूपालचरितं नाम ग्रन्थमपि लिखितवान्। एवं गद्यकाव्यानां साहित्यं इतिहासः समाप्तः। अनन्तरं चम्पूकाव्यस्य इतिहासं पठामः चेत् दशमशताब्द्यां त्रिविक्रमभट्टः नळचम्पू नाम काव्यं लिखितवान्। तत्र तस्य दमयन्तीकथा इत्यपि नाम वर्तते। त्रिविक्रमभट्टः एव मदालसाचम्पू नाम काव्यमपि लिखितवान्। तस्यामेव शताब्द्यां दशमशताब्द्यां सोमदेवः यशस्तिलकचम्पू हरिचन्द्रः जीवन्धरचम्पू च लिखितवन्तौ। एकादशशताब्द्यां भोजः रामायणचम्पू लिखितवान्। सोड्डुलः उदयसुन्दरी कथा नाम चम्पूकाव्यमपि लिखितवान्। एकादशशताब्द्यां वा चतुर्दशतमशताब्द्यां वा अभिनवकालिदासः भागवतचम्पू नाम चम्पूकाव्यं लिखितवान्। चतुर्दशतमशताब्द्याम् अनन्तभट्टः भारतचम्पूः भागवतचम्पूः च लिखितवान्। कथाग्रन्थानां विषये वदामः चेत् पञ्चमशताब्द्याः पूर्वमेव आर्यशूरः जातकमालां लिखितवान्। तत्र 500 पद्यानि वर्तन्ते। षष्ठशताब्द्याः पूर्वं गुणाढ्यः बृहत्कथां लिखितवान्। गद्यरूपेण गद्यशैल्याम् एव बृहत्कथा वर्तते। एकादशशताब्द्याः पूर्वं बुधस्वामी श्लोकसङ्ग्रहं लिखितवान्। एकादशशताब्द्यां सोमदेवः कथासरित्सागरः नाम कथाग्रन्थं लिखितवान्। द्वादशशताब्द्यां शिवदासः वेतालपञ्चविंशतिका नाम ग्रन्थमपि लिखितवान्। एवं कथाग्रन्थानाम् इतिहासः अपि समाप्तः। धन्यवादः।